गोविंद नाम संकीर्तनम गोविंदा गोविंद। ओम श्री गुरुभ्यो नमः। इति श्रीमद्भागवत महापुराणं दशमस्कन्धः अथ 53तमोऽध्यायः। श्रीशुक उवाच वैदर्भ्यात्सतु सन्देशं निशम्य यदुनन्दनः प्रगृह्य पाणिना पाणिं प्रहसन्निदमब्रवीत्। श्रीभगवानुवाच तथाहमपि तच्चित्तो निद्रां च न लभे निशि वेदाहं रुक्मिणा द्वेषान् ममोद्वाहो निवारितः तामानयिष्य उन्मथ्य राजन्यापसदान् मृधे मत्परामनवद्याङ्गीं येतसोऽग्निशिखाम् इव। श्रीशुक उवाच उद्वाहर्क्षं च विज्ञाय रुक्मिण्या मधुसूदनः रथः संयुज्यतामाशु दारुकेत्याह सारथिं स चाश्वैः सुग्रीव मेघपुष्पबलाहकैः युक्तं रथमुपानीय तस्थौ प्राञ्जलिरघृतः आरुह्य स्यन्दनं शौरिः द्विजमारोप्य तूर्णगैः आनर्तादिएकरात्रेण विदर्भानगमध्नयैः राजा सकुण्डिनपतिः पुत्रस्नेहवशं गतः शिशुपालाय स्वां कन्यां दास्यन् कर्माण्यगारयत् पुरं संमृष्टसंसिक्त मार्गरत्न्या चतुष्पथं चित्रध्वजपताकाभिः तोरणैः समलङ्कृतं स्रग्गन्धमाल्याभरणैः विरजोऽम्बरभूषितैः जुष्टं स्त्रीपुरुषैः श्रीमद्गृहैरगुरुधूपितैः पितॄन् देवान् समभ्यर्च्य विप्रांश्च विधिवन् नृप भोजयित्वा यथान्यायं वाचयामास मङ्गलम् सुस्नातां सुदतीं कन्यां कृतकौतुकमङ्गलाम् अहतां शुकयुग्मेन भूषितां भूषणोत्तमैः चक्रुसामर्ग्यजुर्मन्त्रैः बद्ध्वा रक्षां द्विजोत्तमाः पुरोहितोऽथर्वविद्वै जुहावग्रहशान्तये हिरण्यरूप्यवासांसि तिलांश्च गुडमिश्रितान् प्रादाद्धेनुश्च विप्रेभ्यो राजा विधिविधाम्बरः एवं चेदिपति राजा दमघोषसुताय वै कारयामास मन्त्रज्ञैः सर्वमभ्युदयोचितं मदच्युद्भिर्गजानीकैः स्यन्दनैर्हेममालिभिः पत्यश्वसङ्कुलैर्सैन्यैः परीतः कुण्डिनं ययौ तं वै विदर्भाधिपतिः समभ्येत्याभिपूज्य च निवेशयामास मुधा कल्पितान्यनिवेशने तत्र शाल्वो जरासन्धो दन्तवक्त्रो विदूरतः आजग्मुश्चैध्यपक्षीयाः पौण्ड्रकाद्या सहस्रशः कृष्णरामद्विषो यत्ताः कन्यां चैध्याय साधितुं यद्यागत्य हरे कृष्णो रामाद्यैर्यदुभिर्वृतः योऽस्याम संहतास्तेन इति निश्चितमानसाः आजग्मुर्भुभुजः सर्वे समग्रबलवाहनाः श्रुत्वैतद् भगवान् रामो विपक्षीयन् नृपोद्यमम् कृष्णं चैकं गतं हर्तुं कन्यां कलहशङ्कितः बलेन महता सार्धं भ्रातृस्नेहपरिप्लुतः त्वरितः कुण्डिनं प्रागाद् गजाश्वरथपत्तिभिः
भीष्मकन्यावरारोहा काङ्क्षन्त्यागमनं हरेः प्रत्यापत्तिमपश्यन्ति द्विजस्य चिन्तयत्तदा आहोत्रियामान्तरित उद्वागो मिल्परादसः नागच्छत्यरविन्दाक्षो नाहं वेद्म्यत्र कारणं सोऽपि नावर्ततेऽद्यापि मत्सन्देशहरो द्विजः अपि मयि अनवध्यात्मा दृष्ट्वा किञ्चिज्जुगुप्सितं मत्पाणिग्रहणे नूनं नायाति हि कृतोद्यमः दुर्भगाया न मे दाता नानुकूलो महेश्वरः देवी वा विमुखा गौरी रुद्राणी गिरिजा सती एवं चिन्तयति बाला गोविन्दहृतमानसा न्यमीलयत कालज्ञा नेत्रे चाश्रुकलाकुले एवं बद्ध्वाः प्रतीक्षन्त्या गोविन्दागमनं नृप वामवोरुर्भुजो नेत्रम् अस्फुरन् प्रियभाषिणः अत कृष्णविनिर्दिष्टः स एव द्विजसत्तमः अन्तःपुरचरीं देवीं राजपुत्रीं ददर्शः सा तं प्रहृष्टवदनम् अव्यग्रात्मगतिं सती आलक्ष्य लक्षणाभिज्ञा समपृच्छच्चुचिस्मिता तस्या वेदयत्प्राप्तं शशंस यदुनन्दनम् उक्तं च सत्यवचनम् आत्मोपनयनं प्रति तमागतं समाज्ञाय वैदर्भी हृष्टमानसा न पश्यन्ति ब्राह्मणाय प्रियमन्यन्न नाम सा प्राप्तो श्रुत्वा स्वदुहितुः उद्वाह प्रेक्षणोत्सुकौ अभ्ययातूर्यघोषेण रामकृष्णौ समर्हणैः मधुपर्कमुपानीय वासांसि विरजांसि सह उपायनान्यभीष्टानि विधिवत् समपूजयत् तयोर्निवेशनं श्रीमद् उपकल्प्य महामतिः ससैन्ययोः सानुगयोः आतिथ्यं विदधेयता एवं राज्ञां समेतानां यथा वीर्यं यथा वयः यथा बलं यथा वित्तं सर्वैः कामैः समर्हयत् कृष्णमागतमाकर्ण्य विदर्भपुरवासिनः आगत्य नेत्राञ्जलिभिः पपुस्तन्मुखपङ्कजम् अस्यैव भार्या भवितुं रुक्मिण्यर्हति नापरा असावप्यनवध्यात्मा वैष्म्या समुचितः पतिः किञ्चित् सुचरितं यन्नः तेन तुष्टस्त्रिलोककृते अनुगृह्णात् गृह्णात् वैदर्भ्याः पाणिमच्युतः एवं प्रेम कलाबद्धा वदन्ति स्म पुरौकसः कन्या चान्तः पुरात् प्रागाद् भटैर्गुप्ताम्बिकालयं पद्भ्यां विनिर्ययौ द्रष्टुं भवान्याः पादपल्लवं सा चानुध्यायति सम्यक् मुकुन्दचरणाम्बुजं यत वाङ्मातृभिः सार्धं सखीभिः परिवारिता गुप्ता राजभटैः शूरैः सन्नद्धैर्वुध्यतायुधैः मृदङ्गशङ्खपणवाः तूर्यबेर्यश्च जग्निरे नानोपहारबलिभिः वारमुख्या सहस्रशः श्रग्गन्धवस्त्राभरणैः द्विजपत्न्यस्वलङ्कृताः गायन्तश्च स्तुवन्तश्च गायका वाद्यवादकाः परिवर्यवधुं जग्मुः सुतमागधवन्दिनः
आसाद्य देवी सदनं धौतपादकराम्बुजा उपस्पृश्य शुचिः शान्ता प्रविवेशाम्बिकान्तिकं तां वै प्रवयसो बालां विधिज्ञा विप्रयोषितः भवानीं वन्दयाञ्चक्रुः भवपत्नीं भवान्वितां नमस्ये त्वाम्बिके भीक्ष्णं स्वसन्तानयुतां शिवां भूयात् पतिर्मे भगवान् कृष्णस्तदनुमोदताम् अर्भिर्गन्धाक्षतैर्धूपैः वासशृङ्माल्यभूषणैः नानोपहारबलिभिः प्रदीपावलिभिः पृथक् विप्रस्त्रियः पतिमतीः तथा तैः समपूजयत् लवणापूपताम्बूल कण्ठसूत्रफलेक्षुभिः तस्यै स्त्रियस्ताः प्रददुः शेषां युयुजुराशिषः ताभ्यो देव्यै नमश्चक्रे शेषां च जगृहे वधूः मुनिव्रतमथ त्यक्त्वा निश्चक्रामम्बिका गृहात् प्रगृह्य पाणिना भृत्यां रत्नमुद्रोपशोभिना तां देवमायाम् इव वीरमोहिनीं सुमध्यमां कुण्डलमण्डिताननां श्यामां नितम्बार्पितरत्नमेखलां व्यञ्जत्स्तनीं कुन्तलशङ्किते क्षणां शुचिस्मितां बिम्बफलाधरद्युति शोणायमान द्विजकुन्दकुड्मलां पदाचलन्तीं कलहंसगामिनीं शिञ्चत्कलानूपुरधामशोभिना विलोक्य वीरा मुमुहुः समागता यशस्विनस्तत्कृतहृच्छयार्दिताः यां वीक्ष्यते नृपतयस्तदुदारहास व्रीडावलोकहृतचेतस उज्जितास्त्राः पेतुः क्षितौ गजरताश्वगदा विमूढा यात्राचलेन हरयेर्पयतिं स्वशोभां सैवं शनैश्चलयति चलपद्मकोशो प्राप्तिं तदा भगवतः प्रसमीक्षमाना उत्सार्य वामकरजैरलकानपाङ्कैः प्राप्तान् हृयेक्षत नृपान् ददृशेच्युतं सा तां राजकन्यां रतमारुरुक्षतीं जगार कृष्णो द्विषतां समीक्षतां रतं समारोप्य सुपर्णलक्षणं राजन्यचक्रं परिभूय माधवः ततो ययो रामपुरोगमैः शनैः शृगालमध्यादिवभागहृत् हरिः तं मानिनस्वाभिभवं यशक्षयं परे जरासन्दवशानसेहिरे अहो दिगस्मान् यश आत्तधन्वनां गोपैर्हृतं केसरिणां मृगैरिव। ॐ इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां दशमस्कन्धे उत्तरार्धे रुक्मिणीहरणं नाम 53तमोऽध्यायः। सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द गोविन्द। ॐ सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द गोविन्द। ॐ श्री गुरुभ्यो नमः। इति श्रीमद्भागवत महापुराणं दशमस्कन्धः अथ 50तमोऽध्यायः। श्रीशुक उवाच इति सर्वे सुसंरब्धा वाहनारुह्य दंशिताः स्वैर्बलैर्परिक्रान्ता अन्वीयुर्धृतकार्मुकाः तानापततालोक्य यादवानीकयूतपाः तस्तुस्तत्सम्मुखा राजन् विस्फूर्ज्य स्वधनुं शिते अश्वपृष्ठे गजस्कन्धे
रतोपस्ते च कोविदाः मुमुचुः शरवर्षाणि मेघाद्रिष्वपो यथा पत्युर्बलं शरासारैः चन्नं वीक्ष्य सुमध्यमा सौरीडमैक्षतत्वक्त्रं भयविह्वललोचना प्रहस्य भगवानाः मा स्म भैर्वामलोचने विनक्ष्यत् यदुनैवैतत् तावकैषात्रवं बलम् तेषां तद्विक्रमं वीरा गदसङ्कर्षणादयः अमृष्यमाना नाराचैः जग्नुर्हयगजान् रतान् पेतुः शिरांसि रतिनाम् अश्विनां गजिनां भुवि सकुण्डलकिरीटानि सोष्णीशानि च कोटिशः हस्तासासि गदेश्वासाः करभावूरवोऽग्रयः अश्वाश्वतरणागोष्ट्र करमर्त्यशिरांसि च हन्यमानबलानीका वृष्णिभिर्जयकाङ्क्षिभिः राजानो विमुखा जग्मुः जरासन्दपुरःसराः शिशुपालं समभ्येत्य हृतधारमिवातुरं नष्टद्विषं गतोत्साहं शुष्यद्वदनमब्रुवन् भो भो पुरुषशार्दूल दौर्मनस्यमिदं त्यज न प्रिया प्रिययो राजन् निष्ठादेहिषु दृश्यते यथा दारुमयी योषिन् नृत्यते कुहकेच्छया एवम् ईश्वरतन्त्रोऽयम् ईहते सुखदुःखयोः शौरे सप्तदशाहं वै संयुगानि पराजितः त्रयोविंशतिभिः सैन्यैः जिज्ञयेकमहं परं तथाप्यहं न शोचामि न प्रहृष्यामि करिचित् कालेन दैवयुक्तेन जानन् विद्रावितं जगत् अधुनापि वयं सर्वे वीरयूतपयूतपाः पराजिताः पल्गुतन्त्रैः यदुभिः कृष्णपालितैः रिपवो जिग्युरधुना काल आत्मानुसारिणि तदा वयं विजेष्यामो यदा कालः प्रदक्षिणः एवं प्रबोधितो मित्रैः चैर्योगात् सानुगः पुरं हतशेषाः पुनस्तेऽपि ययुः स्वं स्वं पुरं नृपाः रुक्मी तु राक्षसोद्वाहं कृष्णद्विरसहन् स्वसुः पृष्ठतोऽन्वगमत्कृष्णम् अक्षौहिण्यावृतो बली रुक्म्यमर्षिषु संरब्धः शृण्वतां सर्वभूभुजां प्रतिजज्ञे महाबाहुः दंशितः सशरासनः अहत्वा समरे कृष्णम् अप्रत्यूह्य च रुक्मिणीं कुण्डिनं न प्रवेक्ष्यामि सत्यम् एतद्ब्रवीमि वः इत्युक्त्वा रथमारुह्य सारथिं प्राह सत्वरः चोदयाश्वान्यतः कृष्णः तस्य मे संयुगं भवेत् अध्याहं निशितैर्बाणैः गोपालस्य सुदुर्मतेः नेष्ये वीर्यमदं येन स्वसामि प्रसभं हृताम् विकत्तमानः कुमतिः ईश्वरस्याप्रमाणवित् रतेनैकेन गोविन्दं तिष्ठ तिष्ठेद्यताह्वयत् धनुर्विगृह्य सुदृढं जग्ने कृष्णं त्रिभिः शरैः आहचात्रक्षणं तिष्ठ यदूनां कुलपांसन कुत्र यासि स्वसारं मे मुषित्वा ध्वांशवद्हविः हरिष्येद्यमदं मन्द मायिनः कूटयोधिनः यावन्न मे हतो बाणैः शयितामुञ्च दारिकां स्मयन् कृष्णो धनुश्चित्वा षड्भिर्विव्याधरुक्मिणम् अष्टभिश्चतुरो वाहान् द्वाभ्यां सूतं ध्वजं त्रिभिः
स चान्यद्धनुराधाय कृष्णं विव्याध पञ्चभिः तैस्ताडितः शरौघैस्तु चिच्छेदधनुरच्युतः पुनरन्यद्वुपादत्त तदप्यच्चिनदव्ययः परिघं पट्टिशं शूलं चर्मासि शक्तितोमरौ यद्यदायुधामादत्त तत्सर्वं सोच्छिनद्हरिः ततो रथादवप्लुत्य खड्गपाणिर्जिघांसया कृष्णमभ्यद्रवत् क्रुद्धः पतङ्ग इव पावकं तस्य चापततः खड्गं तिलशश्चर्म चेषुभिः चित्वासि माददे दिग्मं रुक्मिणीं हन्तुमुद्यतः दृष्ट्वा भ्रातृवधोद्योगं रुक्मिणी भयविह्वला पतित्वा पादयोर्भर्तुः उवाच करुणं सती योगेश्वरा प्रमेयात्मन् देवदेव जगत्पते हन्तुं नार्हसि कल्याण भ्रातरं मे महाभुज। श्रीशुक उवाच तया परित्रासविकम्पिताङ्गया शुचावशुष्यन्मुखरुद्धकण्ठया कातर्यविश्रंसितहेममालया गृहीतपादः करुणोऽन्यवर्तत शैलेन बद्ध्वा तमसाधुकारिणं सश्मश्रुकेशं प्रवपन्यरूपयत् तावन्नमर्धुपरसैन्यमद्भुतं यदुप्रवीरा नलिनीं यथा गजाः कृष्णान्तिकम् उपव्रज्य ददृशुस्तत्र रुक्मिणं तथा भूतं हतप्रायं दृष्ट्वा सङ्कर्षणो विभुः विमुच्य बद्धं करुणो भगवान् कृष्णमब्रवीत् असाद्विदं त्वया कृष्ण कृतमस्मज्जुगुप्सितं वपनं श्मश्रुकेशानां वैरूप्यं सुहृदो वदः मैवास्मान् साध्यसूयेता भ्रातुर्वैरूप्यचिन्तया सुखदुःखदो न चान्योऽस्ति यतः स्वकृतबुग्भुमान् बन्धोर्वदार्हदोषोऽपि न बन्धोर्वदमर्हति त्याज्यस्वेनैव दोषेण हतः किं हन्यते पुनः क्षत्रियाणामयं धर्मः प्रजापतिविनिर्मितः भ्रातापि भ्रातरं हन्याद् येन घोरतरस्ततः राज्यस्य भूमिर्वित्तस्य स्त्रियो मानस्य तेजसः मानिनोऽन्यस्य वा हेतोः श्रीमदान्धाः क्षिपन्तिः तवेयं विषमा बुद्धिः सर्वभूतेषु दुर्हृदां यन्मन्यसे सदा भद्रं सुहृदां भद्रमज्ञवत् आत्ममोहो नृणां येष कल्प्यते देवमायया सुहृद्दुर्हृदुदासीन इति देहात्ममानिनाम् एक एव परो हि आत्मा सर्वेषामपि देहिनां नान्येव गृह्यते मूढैः यथा ज्योतिर्यथा नभः देह आद्यन्तमानेश द्रव्यप्राणगुणात्मकः आत्मन्यविद्यया क्लृप्तः संसारयति देहिनम् नात्मनोऽन्येन संयोगो वियोगश्चासतः सति तद्धेतुत्वात् तत्प्रसिद्धेः दृग्रूपाभ्यां यथा रवेः जन्मादयस्तु देहस्य विक्रियानात्मनः क्वचित् कलानाम् इव नैवेदोः मृतिर्हि यस्य कुहिर्यिव यथा शयानात्मानं विषयान् फलमेव च अनुभुङ्क्तेऽप्यसत्यर्थे तथाप्नोत्यबुधो भवम् तस्मादज्ञानजं शोकम् आत्मशोषविमोहनं तत्त्वज्ञानेन निर्हृत्य स्वस्था भव शुचिस्मिते। श्रीशुक उवाच
एवं भगवता तन्वी रामेण प्रतिबोधिता वैमनस्यं परित्यज्य मनोबुद्ध्या समादधे प्राणावशेषमुत्सृष्टो द्विबिर्हतबलप्रभः स्मरन् विरूपकरणं विततात्ममनोरथः चक्रे भोजकटं नाम निवासाय महत्पुरम् अहत्वा दुर्मतिं कृष्णम् अप्रत्यूह्य यवीयसीं कुण्डिनं न प्रवेक्ष्यामि इति युक्त्वा तत्रावसदृशा भगवान् भीष्मकसुतां एवं निर्जित्य भूमिपान् पुरमानीय विधिवद्वुपयेमे कुरुद्वः तदा महोत्सवो नॄणां यदुपुर्यां गृहे गृहे अभूदनन्यभावानां कृष्णे यदुपतौ नृप नरा नार्यश्च मुदिताः प्रमृष्टमणिकुण्डलाः पारिबर्हमुपाजगृः वरयोश्चित्रवाससोः सा वृष्णिपुर्युक्तभितेन्द्रकेतुभिः विचित्रमाल्याम्बररत्नतोरणैः बभौ प्रतित्वार्युपक्लृप्तमङ्गलैः आपूर्णकुम्भागुरुधूपदीपकैः सिक्तमार्गामदच्युद्भिः आहूतप्रेष्ठभूभुजां गजैर्ध्वासु परामृष्ट रम्भाभूगोपशोभिता कुरु सृञ्जय कैकेय विदर्भयदुकुन्तयः मितो मुमुदिरे तस्मिन् सम्भ्रमात् परिधावतां रुक्मिण्याहरणं श्रुत्वा गीयमानं ततस्ततः राजानो राजकन्याश्च बभूवुर्वृषविस्मिताः द्वारकायामभूत् राजन् महामोदः पुरौकसां रुक्मिण्या रमयोपेतं दृष्ट्वा कृष्णं श्रियः पतिम्। ॐ इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां दशमस्कन्धे उत्तरार्धे रुक्मिण्युद्वाये चतुःपञ्चाशत्तमोऽध्यायः। सर्वत्र गोविन्द नाम संकीर्तनं गोविन्द गोविन्द। ॐ सर्वत्र गोविन्द नाम संकीर्तनं गोविन्द गोविन्द। ॐ श्री गुरुभ्यो नमः। इति श्रीमद्भागवत महापुराणं दशमस्कन्धः अथ पञ्चपञ्चाशत्तमोऽध्यायः। श्रीशुक उवाच कामस्तु वासुदेवांशो दग्धः प्राग्रुद्रमन्युना देहोपपत्तये भूयः तमेव प्रत्यपद्यत स एव जातो वैदर्भ्यां कृष्णवीर्यसमुद्भवः प्रद्युम्न इति विख्यातः सर्वतो नवमः पितुः तं शम्बरकामरूपी हृत्वा तोकमनिर्दशं स विदित्वात्मनः शत्रुं प्रास्योदन्वत्यगाद् गृहं तं निर्जगार बलवान् मीनसोऽप्यपरैः सह वृतो जालेन महता गृहीतो मत्स्यजीविभिः तं शम्बराय कैवर्ता उपाजगृर्वुपायनं सूदामहानसं नीत्वा अवध्यन् स्वदिति नाद्भुतं दृष्ट्वा तदुदरे बालं मायावत्यै न्यवेदयन् नारदो कथयत् सर्वं तस्याशङ्कितचेतसः बालस्य तत्त्वमुत्पत्तिं मत्स्योदरनिवेशनं सा च कामस्य वै पत्नी रतिर्नाम यशस्विनी पत्युर्निर्दग्धदेहस्य देहोत्पत्तिं प्रतीक्षति निरूपिता शम्बरेण सा सुपौधनसाधने
कामदेवं शिशिं बुद्ध्वा चक्रे स्नेहं तदार्भके नातिदीर्घेन कालेन स कार्ष्णीरूढयौवनः जनयामास नारीणां वीक्षन्तीनां च विभ्रमं सा तं पतिं पद्मदलाय देक्षणं प्रलम्बबाहुं नरलोकसुन्दरं सौव्रीडहासोतभितब्रुवेक्षति प्रीत्योपतस्ते रतिरङ्गसौरतैः तामाग भगवान् कार्ष्णिये मातस्ते मतिरन्यता मातृभावमतिक्रम्य वर्तसे कामिनी यथा रतिरुवाच भवान् नारायणसुतः शम्बरेणावृतो गृहात् अहं ते धिक्कृता पत्नी रतिः कामो भवान् प्रभो एष त्वान्निर्दशं सिन्धो अक्षिपच्चम्भरोऽसुरः मत्स्योग्रसीत्तदुदराध इह प्राप्तो भवान् प्रभो तमिमं जयि दुर्दर्शं दुर्जयं शत्रुमात्मनः मायाशतविधं त्वं च मायाभिर्मोहनादिभिः परिशोचति ते माता कुररीव गतप्रजा पुत्रस्नेहाकुलाधीना विवत्सा गौरिवातुरा प्रभाष्यैवं ददो विद्यां प्रद्युम्नाय महात्मने मायावती महामायां सर्वमायाविनाशिनीं स च शम्बरमभ्येत्य संयुगाय समाह्वयत् अविषह्यैस्तमाक्षेपैः क्षिपन् सञ्जनयन् कलिं सोऽधिक्षिप्तो दुर्वचोभिः पादाहत इवोरगः निश्चक्रामगदापानिः अमर्षाताम्रलोचनः गदामाविद्यतरसा प्रद्युम्नाय महात्मने प्रक्षिप्य व्यनदन्नादं वज्रनिष्पेषनिष्ठुरं तामापतन्तीं भगवान् प्रद्युम्नो गदया गदाम् अपास्य शत्रवे क्रुद्धः प्राहिणोत्स्वगदां नृप स च मायां समाश्रित्य दैतेयीं मयदर्शितां मुमुचेस्त्रमयं वर्षं कार्ष्णो वैहायसोऽसुरः बाध्यमानोऽस्त्रवर्षेण रौक्मिणेयो महारथः सत्त्वात्मिकां महाविद्यां सर्वमायोपमर्दिनीं ततो गौह्यकगान्धर्व पैशाचोरगराक्षसीः प्रायुङ्क्तशतशो दैत्यः कार्ष्णिर्व्यदमयत्सताः निषादमसिमुद्यम्य सकिरीटं सकुण्डलं शम्बरस्य शिरः कायात् ताम्रश्मश्रुवोजसाहरत् आकीर्यमानो दिविजैः स्तुवद्भिः कुसुमोत्करैः भार्ययाम्भरचारिण्या पुरं नीतो विहाय सा अन्तःपुरवरं राजन् ललनाशतसङ्कुलं विवेश पत्न्या गगनाद् विद्युतेव बलाहकः तं दृष्ट्वा जलदश्यामं पीतकौशेयवाससं प्रलम्बबाहुं ताम्राक्षं सुस्मितं रुचिराननं स्वलङ्कृतमुकाम्बोजं नीलवक्रालकालिभिः कृष्णं मत्वा स्त्रियो ह्रीता निलिल्युस्तत्र तत्रः अवधार्य शनैरीषद् वैलक्षण्येन योषितः उपजग्मुः प्रमुदिताः सस्त्रीरत्नं सुविस्मिताः अतत्तत्रासितापाङ्गी वैदर्भी वल्गुभाषिणी अस्मरत् स्वसुतं नष्टं स्नेहस्नुतपयोधरा कोऽन्वयं नरवैधूर्यः कस्य वा कमलेक्षणः
धृतः कया वा जठरे केयं लब्धा त्वनेन वा मम चाप्यात्मजो नष्टो नीतो यः सूतिका गृहात् एतत्तुल्यवयो रूपो यदि जीवति कुत्रचित् कथं त्वनेन सम्प्राप्तं सारूप्यं शार्ङ्गधन्वनः आकृत्यावयवैर्गत्या स्वरहासावलोकनैः स एव वा भवेन्नूनं यो मे गर्भे धृतोर्बकः अमुष्मिन् प्रीतिरधिका वामस्फुरति मे भुजः एवं मीमांसमानायां वैदर्भ्यां देवकीसुतः देवक्यानकदुन्दुभ्याम् उत्तमश्लोकागमते विज्ञातार्थोऽपि भगवान् तूष्णीमास जनार्दनः नारदो गतयत्सर्वं शम्बराहरणादिकं तच्छ्रुत्वा मगदाश्चर्यं कृष्णान्तः पुरयोषितः अभ्यनन्दन् बहूनब्धान् नष्टं मृतमिवागतम् देवकी वसुदेवश्च कृष्णरामौ तथा स्त्रियः दम्पती तौ परिष्वज्य रुक्मिणी च ययुर्मुदम् नष्टं प्रद्युम्नमायातम् आकर्ण्यद्वारकौकसः अहो मृत इवायातो बालोद्दिष्ट्येति हा ब्रुवन् यं वै मुहुः पितृस्वरूपनिजेशभावाः तन्मातरो यदभजन् रगरूढभावाः चित्रं न तत्कलु रमास्पदबिम्बबिम्बे कामे स्मरेक्षिविषये किमुतान्यनार्यः। ॐ इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां दशमस्कन्धे उत्तरार्धे प्रद्युम्नोत्पत्तिनिरूपणं नाम पञ्चपञ्चाशत्तमोऽध्यायः। सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द गोविन्द।